लौहित्यनिर्जितजपाकुसुमानुरागाम् पाशाङ्कुशे धनुरिषूनपि धारयन्ति ताम्रायतामरुणमाल्यविशेषभूषा ताम्बूलपूरितमुखीं त्रिपुरां नमामि। शिवशक्त्या युक्तो यदि भवति शक्तप्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वामाराध्यां हरिहरविरिञ्जादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्य प्रभवति। तनीयां सम्पांसुं तव चरणपङ्गेरुहभवं विरिञ्जि सञ्जिन्वन् विरचयति लोकानविकलं। वहत्येनं शौरिः कथमपि सहस्रेण शिरसां हरः संक्षुद्यैनं भजति भसितोद्धूलनविधिम्। अविद्यानामन्दस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तबगमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति। त्वदन्य पाणिभ्यामभयवरदो देवतगणः त्वमेका नैवासि प्रकटितवराभीत्यभिनया। भयात् त्रातुं दातुं बलमपि च वाञ्छासमधिकं शरण्ये लोकानां तव हि चरणावेव निपुणौ। हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननीं पुरा नारी भूत्वा पुररिपुमपि क्षोभमनयत्। स्मरोऽपि त्वां नत्वा रतिनयनलेह्येन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महताम्। धनुत्पौष्पं मौर्वी मधुकरमयी पञ्जविशिखा वसन्तः सामन्दो मलयमरुदायो धनरथ। तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपामपाङ्गात्ते लब्ध्वा जगदिदमनङ्गो विजयते। क्वर्णत्काञ्जीदामा करिकळभकुम्भस्तननता परिक्षीणा मध्ये परिणत शरच्चन्द्रवदना। धनुर्बाणान् पाशं सृणिमपि दधाना करतलैः पुरस्तादास्तां न पुरमधितुराहो पुरुषिका। सुधा सिन्धोर्मध्ये सुरविटपिवाडी परिवृते मणिद्वीपे नीपोपवनवति
चिन्तामणिगृहे शिवाकारे मञ्जे परमशिवपर्यङ्गनिलयां भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरीम्। महीं मूलाधारे कमपि मणिपुरे हुतवहम् स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोबिभ्रूमध्ये सकलमपि भित्त्वा कुलपथं सहसारे पद्मे सहरहसि पत्या विहरसे। सुधाधारासारैश्चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नायमहसः अवाप्य स्वां भूमिं भुजगनिभमध्युष्टवलयं स्वमात्मानं कृत्वा स्वपिषि कुलकुण्डे कुहरिणी। चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्जभिरपि प्रभिन्नाभिः शम्भोर्नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशद्वसुदलकलाश्र त्रिवलय त्रिरेखाभिः सार्धं तव शरणकोणाः परिणताः। त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदालोकौत्सुक्यादमरललना यान्ति मनसा तपोभिर्दुष्प्रापामपि गिरिश सायुज्य पदवीम्। नरं वर्षीयांसं नयनविरसं नर्मसुजडम् तवापाङ्गालोके पतितमनुधावन्ति शतशः गलद्वेणीबन्धाः कुचकलशविस्रस्तसिजया हठात् त्रुट्यत्काञ्जो विगलितदुकूला युवतयः। क्षितौ षट्पञ्चाशद्विसमधिकपञ्चाशदुदके हुताशे द्वाषष्टिश्चतुरधिकपञ्चाशदनिले दिवि द्विषट्त्रिंशन्मनसि च चतुष्षष्टिरिति ये मयूखास्तेषामप्युपरि तव पादाम्बुजयुगम्। शरज्योत्स्नाशुभ्रां शशियुतजडाजूटमकुटां वरत्रासत्राणस्फटिकघटिका पुस्तककरां सकृन्नत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीर द्राक्ष मधुरिमधुरीणाः भणितयः। कवीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः
कतिचिदरुणामेव भवतीं विरिञ्जि प्रेयस्यास्तरुणतर शृङ्गारलहरी गभीराभिर्वाग्भिर्विदधति सतां रञ्जनममी सवित्रेभिर्वाचां शशिमणिशिलाभङ्गरुचिभिर्वशिन्याद्याभिस्त्वां सहजननी सञ्जिन्दयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिर्वचोभिर्वाग्देवी वदनकमलामोद मधुरैः तनुच्छायाभिस्ते तरुणतरणि श्रीसरणिभिर्दिवं सर्वामुर्वीमरुणिमनिमग्नां स्मरति यः भवन्द्यस्य त्रस्यद्वनहरिणशालीननयना सहोर्वश्या वश्याः कतिकदिनगीर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुजयुगमधस्तस्य तदधो हरार्थं ध्यायेद्यो हरमहिषी ते मन्मथकलां ससद्य संक्षोभं नयदि वनिता इत्यतिलघु त्रिलोकीमप्याशु भ्रमयति रवीन्दुस्तनयुगाम् किरन्दीम् अङ्गेभ्य किरणनिकुरुम्बामृतरसं हृदि त्वाम् आधत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्दाधिप इव ज्वरप्लुष्टान् दृष्ट्या सुघयति सुधाधारसिरया तडिल्लेखा तन्वीं तपनशशिवैश्वानरमयीं निषण्णां षण्णामप्युपरि कमलानां तव कलां महापद्माडव्यां मृदितमलमायेन मनसा महान्तः पश्यन्तो दधति परमाह्लादलहरी भवानी त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानी त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्यपदवीं मुकुन्द ब्रह्मेन्द्रस्फुटमकुट नीराजित पदाम् त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्थं शम्भोरपरमपि शङ्गे हृतमभूल् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामानम्रं कुडिलशशि चूडालमकुटम् जगत्सूते धाता हरिरवतिरुद्रः क्षपयते तिरस्कुर्वन्नेतल् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवः
तवाज्ञामालम्ब्य क्षणचलितयोर्भ्रूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेल् पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिता हेते शश्वन् मुकुलितकरोत्तंस मकुटाः विरिञ्जि पञ्जत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनाशो भजति धनदो याति निधनम् वितन्द्री माहेन्द्री विततिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पशिल्पं सकलमपि मुद्राविरचना गदिप्रादक्षिण्यक्रमणमशनाद्याहुतिविधि प्रणाम संवेशः सुखमखिलमात्मार्पणदृशा सपर्यायस्तव भवतु यन्मे विलसितम् सुधामप्यास्वाद्य प्रतिभयजरामृत्युहरिणीं विपद्यन्ते विश्वे विधिशतमघाद्यादिविशदः कराळं यल्क्ष्वेळं कबलिदवद कालकलनात् न शम्भोस्तन्मूलं तव जननी ताडङ्गमहिमा किरीडं वैरिञ्जं परिहरपुर कैडभभिद कठोरे कोडीरे स्खलसि जहि जम्भारिमकुटं प्रनम्रे श्वेतेषु प्रसभमुपयातस्य भवनं भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभिर्घृणिभिरणिमाद्याभिरभितो निषेव्ये नित्ये त्वामहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयनसमृद्धिं त्रिनयतो महासंवर्ताग्निर्विरचयति नीराजनविधिम् चतुष्षष्ट्या तन्द्रैः सकलमधिसन्धाय भुवनं स्थित तत्तल्सिद्धिप्रसवपरतन्द्रैः पशुपतिः पुनस्त्वन्निर्बन्धादखिलपुरुषार्थैकघटना स्वतन्त्रं ते तन्द्रं क्षितितलम् आवातीतरदिदम् शिवशक्तिः कामः क्षितिरधरवि शीतकिरणः स्मरोऽहंस शक्रस्तदनु च परामारहरय अमीहृल्लेखाभिस्तिस्त्रिभिरवसानेषु घटिताः भजन्ते वर्णास्ते तव जननी
नामावयवताम् स्मरं योनिं लक्ष्मीं त्रितयमिदमादौ तव मनोनिधायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणिगुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वन्तः सुरभिघृतधाराहुतिशतैः शरीरं त्वं शम्भो शशिमिहिरवक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मानमनघम् अत शेषीत्ययमुभयसाधारणतया स्थितसम्बन्धो वां समरसपरानन्दपरयोः मनस्त्वं व्योमत्वं मरुदसि मरुत्सारधिरसि त्वमापस्त्वं भूमिस्त्वयि परिणतायां न हि परं त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवति भावेन बिभृशे तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भुं वन्दे परिमिलितपार्श्वं परचिदा यमाराध्यन् भक्त्या रविशशिशुचीनामविषये निरालोके लोके निवसति भालोकभुवने विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनगं शिवं सेवे देवीमपि शिवसमानव्यवसितां ययोः कान्त्या यान्त्या शशिकिरणसारूप्यसरणेर्विधूतान्दर्ध्वान्त विलसति चकोरीव जगति समुन्मीलत् संवित् कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरम् यदालापादष्टादशगुणितविद्या परिणति यदा दत्ते दोषाल् गुणमखिलमभ्यपयैव तव स्वाधिष्ठाने हुदवहमधिष्ठाय निरतं तमीडे संवर्तं जननी महतीं तां च समयां यदा लोके लोकान् दहति महति क्रोधकलिते दयार्द्रा या दृष्टिः शिशिरमुपचारं रचयति तडित्वन्दं शक्त्या तिमिरपरिपन्थिस्फुरणया स्फुरन्नानारत्नाभरणपरिणद्धेन्द्रधनुषं तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम् तवाधारे मूले सहसमयया लास्यपरया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयया सनाथाभ्यां जज्ञे
जनगजननी मज्जगदिदम् गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीडं ते हैमं हिमगिरिसुते कीर्तयति यः स नीडे यच्छायाच्छुरणशबलं चन्द्रशकलं धनुष्यौनासीरं किमिति न निबध्नाति धिषणाम् धुनोतु ध्वान्तं नस्तुलितदलितेन्दीवरवनं घनस्निग्धश्लष्णं चिगुरनिकुरुम्बं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन् मन्ये वलमथन वाडी विडपिना तनोतु क्षेमं नस्तव वदन सौन्दर्यलहरी परिवाह स्रोत सरणिरिव सीमन्दसरणिः वहन्ति सिन्दूरं प्रबलकबरी भारतिमिरद्विषां वृन्दैर्बन्धीकृतमिव नवीनार्ककिरणम् अराळैः स्वाभाव्यादळिगळभस श्रीभिरळकैः परीतं ते वक्त्रं परिहसति पङ्गेरुहरुचिं दरस्मेरे यस्मिन् दशनरुचिकिञ्जल्करुचिरे सुगन्धौ माद्यन्ति स्मरदहनचक्षुर्मधुलिह ललाडं लावण्यद्युतिविमलमाभाति तव यत् द्वितीयं तन्मन्ये मकुटघटितं चन्द्रशकलम् विपर्यासन्न्यासादुभयमपि सम्भूय च मिध सुधालेपस्यूतिः परिणमति राकाहिमकरः भ्रुवौ भुग्ने किञ्चित् भुवनभयभङ्गौ व्यसनिनि त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणं धनुर्मन्ये सव्येतरकरगृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्दरमुमे अहसूते सव्यं तव नयनमर्कात्मकतया त्रियामां वामं ते सृजति रजनीनायकतया तृतीया ते दृष्टिर्दरदलितहेमाम्बुजरुचिः समाधत्ते सन्ध्यां दिवस निशयोरन्दरचरीम् विशाला कल्याणी स्फुटरुचिरयोध्या कुवलयैः कृपाधाराधारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगरविस्तारविजया ध्रुवं तत्तन्नाम व्यवहरणयोग्या विजयते कवीनां सन्दर्भस्तबगमकरन्दैकरसिकं कडाक्षव्याक्षेप भ्रमरकळभौ कर्णयुगलम् अमुञ्जन्दौ दृष्ट्वा
तव नवरसास्वादतरलावसूयासं सर्गादलिगनयनं किञ्चिदरुणम् शिवे ये शृङ्गारार्द्रा तदितरजने कुत्सनपरा सरोषा गङ्गायां गिरिशचरिते विस्मयवदी हराहिभ्यो भीता सरसिरुह सौभाग्यजननी सखीषु स्मेरा ते मयि जननी दृष्टिः सकरुणा गते कर्णाभ्यर्णं गरुत इव पक्ष्माणि दधति पुराम्भेत्तुश्चित्तप्रशमरसविद्रावणफले इमे नेत्रे गोत्राधरपति कुलोत्तंसकलिके तवाकर्णाकृष्टस्मरशरविलासं कलयतः विभक्तत्रयीवर्ण्यं व्यतिकरितलीलाञ्जनतया विभादित्वं नेत्रत्रिदयमिदमीशानदयिते पुनः स्रष्टुं देवान् द्रुहिणहरिरुद्रानुपरतान् रजसत्वं बिभ्रत्तम इति गुणानां त्रयमिव पवित्रीकर्तुं न पशुपतिपराधीनहृदये दया मित्रैर्नेत्रैररुणधवलश्यामरुचिभिः न दशोर्णो गङ्गातपनतनयेदि ध्रुवममुम् त्रयाणां तीर्थानामुपनयसि सम्भेदमनखम् निमेषोन्मेषाभ्या प्रलयमुदयं याति जगति तवेत्याहु सन्तो धरणिधरराजन्यतनये त्वदुन्मेषाज्जातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्गे परिहृतनिमेषास्तव दृशः तवापर्णे कर्णे जपनयनपैशून्यचकिताः निलीयन्ते तोये नियतमनिमेषाशभरिकाः इयञ्च श्रीर्बद्धच्छदपुडकवाटं कुवलयं जहाति प्रत्यूषे निशि च विखडय्य प्रविशति दृशाद्राखीयस्य दरदलितनीलोत्पलरुचा दवीयांसं दीनं स्नपय कृपया मामपि शिवे अनेनायं धन्यो भवति न च ते हानिरियता वने वा हर्म्ये वा समकरनिपातो हिमकरः हराळं ते पाळीयुगळमगराजन्यतनये न केशामाधत्ते कुसुमशर कोदण्डकुतुकं तिरश्चीनो यत्र श्रवणपदमुल्लङ्घ्य विलसन्नपाङ्गव्यासङ्गो दिशति शरसन्धानधिषणान् स्फुरत्
गण्डाभोगप्रतिफलितताडङ्गयुगलं चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथं यमारुह्य द्रुह्यत्यवनिरथमर्केन्दुचरणं महावीरो मारः प्रमथपतये सज्जितवते सरस्वत्या सूक्तिरमृतलहरी कौशलहरीः पिबन्द्याः शर्वाणि श्रवणचुळुकाभ्यामविरलं चमत्कार श्लाघाचलितशिरसः कुण्डलगणो झणत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते असौ नासावंशस्तु हिनगिरिवंशध्वजपटि त्वदीयो नेदीय भलतु भलमस्माकमुचितं वहत्यन्तर्मुक्ताः शिशिरकरनिश्वासगलितं समृद्ध्या यत्तासां बहिरपि च मुक्तामणिधरः प्रकृत्या रक्तायास्तव सुदति दन्दच्छदरुचेः प्रवक्ष्ये ये सादृश्यं जनयतु भलं विद्रुमलता न बिम्बं तद्बिम्बप्रतिफलनरागादरुणितं तुलामध्यारोढुं कथमिव विलज्जेत कलया स्मितज्योत्स्नाजालं तव वदनचन्द्रस्य पिबताम् चकोराणामासीदतिरसतया चञ्जुजडिमा हतस्ते शीतांशोरमृतलहरीमाम्लरुचय पिबन्ति स्वच्छन्दं निशि निशि भृशं काञ्जिकधिया अविश्रान्तं पत्युर्गुणगणकथाम्रेडन जपा जपा पुष्पच्छाया तव जननी जिह्वा जयति सा यदग्रासीनायाः स्फटिकदृशदच्छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा रणे जित्वा दैत्यानपहृतशिरस्त्रैः कवचिभिर्निवृत्तैश्चण्डांशत्रिपुरहरनिर्माल्यविमुखैः विशाखेन्द्रोपेन्द्रैः शशिविशदकर्पूरशकलाः विलीयन्ते मादस्तव वदनताम्बूलकबलाः विपञ्जा गायन्ति विविधमपदानं पशुपदेः त्वयारब्धे वक्तुं चलितशिरसा साधुवचने तदीयैर्माधुर्यैरपलपिततन्द्रीकलरवां निजां वीणां वाणी निचुलयदि चोळेन निभृतम् कराग्रेण स्पृष्टं तुहिनगिरिणा वत्सलतया गिरीशेनोदस्तं मुहुरधरपानाकुलतया करग्राह्यं शम्भोर्मुखमुकुरवृन्तं गिरिसुते कथंकारं ब्रूमस्तव चुबुगमौपम्यरहितम् भुजाश्लेषान्नित्यं पुरदमयितु
कण्डगवदी तव ग्रीवा धत्ते मुखकमलनाळश्रियमियं स्वत श्वेता काळागरु बहुलजम्बालमलिना मृणाली लालित्यं वहति यदधो हारलतिका गळे रेखास्तिस्रो गतिगमक गीतेक निपुणे विवाहव्यानद्ध प्रगुणगुणसंख्या प्रतिभुव विराजन्ते नानाविधमधुररागाकरभुवां त्रयाणां ग्रामाणां स्थितिनियम सीमान इव ते मृणाली मृद्वीनां तव भुजलतानां चतसृणां चतुर्भिः सौन्दर्यं सरसिजभव स्तौति वदनैः नखेभ्यः सन्द्रस्यन् प्रथममधनादन्दकरिपोः चतुर्णां शीर्षाणां सममभयहस्तार्पणधिया नखानामुद्योतैर्नवनलिनरागं विहसतां कराणां ते कान्तिं कथय कथयाम कथमुमे कयाचिद्वा साम्यं भजतु कलया हन्दकमलं यदि क्रीडल्लक्ष्मी चरणतललाक्षारसचणम् समं देवी स्कन्दद्विपवदनपीतं स्तनयुगं तवेदं न घेतं हरतु सततं प्रस्नुतमुखं यदालोक्याशङ्गाकुलितहृदयो हासजनक स्वकुम्भौ हेरम्ब परिमृशति हस्तेन झटिति अमूते वक्षोजावमृतरसमाणिक्यकुतुपौ न सन्देहस्पन्दो नगपतिपताके मनसि न पिबन्दौ तौ यस्मादविदितवधूसङ्गरसिकौ कुमारावद्यापि द्विरदवदन क्रौञ्जदलनौ वहत्यम्ब स्तम्भेरमदनुजकुम्भप्रकृतिभिः समारब्धां मुक्तामणिभिरमलां हारलतिकां कुचाभोगो बिम्बाधररुचिभिरन्दशबलितां प्रतापव्यामिश्रां पुरदमयितु कीर्तिमिव ते तव स्तन्यं मन्ये धरणिधरकन्ये हृदयत पयपारावार परिवहति सारस्वतमिव दयावत्या दत्तं द्रविडशिशुरास्वाद्य तव यत् कवीनां प्रौढानामजनि कमनीय कवयिता हरक्रोधज्वालावलिभिरवलीढेन वपुषा गभीरे ते नाभिसरसि कृतसङ्गो मनसि जः समुत्तस्थौ तस्मादजलतनये धूमलतिका जनस्तां जानीते जननी तव रोमावलिरिति यदेतत्कालिन्दी तनुतरतरङ्गाकृति शिवे कृशे मध्ये किञ्चिज्जननी
तव यत् भाति सुधियां विमर्दादन्योन्यं कुचकलशयोरन्दरगतं तनूभूतं व्योम प्रविशदिव नाभिं कुहरिणीम् स्थिरो गंगावर्त स्तनमुकुलरोमावलिलताकलावालं कुण्डं कुसुमशरतेजोहुदभुज रतेर्लीलागारं किमपि तव नाभिर्गिरिसुते बिलद्वारं सिद्धेर्गिरिशनयनानां विजयते निसर्गक्षीणस्य स्तनतडभरेण क्लमजुषो नमन्मूर्तेर्नारीतिलक शनकैस्तृट्यत इव चिरं ते मध्यस्य त्रुटिततडिनीतीरतरुणा समावस्थास्थेम्नो भवतु कुशलं शैलतनये कुचौ सद्य स्विद्यत्तडघटितकूर्पासभिदुरौ कषन्तौ दोर्मूले कनककलशाभौ कलयता तव त्रातुं भङ्गादलमिति वलग्नं तनुभुवा त्रिधानद्धं देवी त्रिवलिलवली वल्लिभिरिवा गुरुत्वं विस्तारं क्षितिधरपदि पार्वती निजान्निदम्बादाच्छिद्य त्वयि हरणरूपेण निदधे अधस्ते विस्तीर्णो गुरुरयमशेषां वसुमतीं निदङ्बक्प्राग्भार स्थगयदि लघुत्वं नयति च करीन्द्राणां शुण्डान् कनककदलीकाण्डपडलीमुभाभ्यामूरुभ्यामुभयमपि निर्जित्य भवति सुवृत्ताभ्यां पत्यु प्रणतिकठिनाभ्यां गिरिसुते विधिज्ञे जानुभ्यां विबुधकरिकुम्भद्वयमपि पराजेतुं रुद्रं द्विगुणशरगर्भौ गिरिसुते निषङ्गौ जङ्घे ते विषमविशिखो बाढमकृता यदग्रे दृश्यन्ते दशशरफलाः पादयुगळी नखाग्रच्छत्मानः सुरमकुडशाणैकनिशिताः श्रुतीनां मूर्धानो दधति तव यौ शेखरतया ममाप्येतौ मातः शिरसि दयया धेहि चरणौ ययोः पाद्यं पादः पशुपतिजडाजूटतडिनी ययोर्लाक्षालक्ष्मीररुणहरि चूडामणिरुचिः नमो वाकं भ्रूमो नयनरमणीयाय पदयोः तवास्मै द्वन्द्वाय स्फुटरुचिरसालक्तकवते असूयत्यत्यन्दं यदभिहननाय स्पृहयते पशूनामीशान प्रमदवन कङ्गेलितरवे मृषा कृत्वा गोत्रस्खलनमधवैलक्ष्यनमितं ललाडे भर्तारं चरणकमले ताडयति ते चिरादन्दशल्यं दहनकृतमुन्मीलितवता तुलाकोडिक्वाणैः किलिकिलितमीशान रिपुणा
हिमानि हन्तव्यं हिमगिरिनिवासैकचतुरौ निशायां निद्राणं निशि चरमभागे च विशदौ वरं लक्ष्मीपात्रं श्रियमधिसृजन्तौ समयिनां सरोजं त्वत्पादौ जननी जयतश्चित्रमिह किम् पदं ते कीर्तीनां प्रपदमपदं देवी विपदां कथं नीतं सद्भिः कठिनकमढीकर्परतुलां कथं वा बाहुभ्यामुपयमनकाले पुरभिदा यदा दायन्यस्तं दृशदि दयमानेन मनसा नखैर्नाकस्त्रीणां करकमलसङ्कोचशशिभिस्तरूणां दिव्यानां हसत इव ते चण्डी चरणौ भलानि स्वस्तेभ्यः किसलयकराग्रेण ददतां दरिद्रेभ्यो भद्रां श्रियमनिशम् अह्नाय ददतौ ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशीम् अमन्दं सौन्दर्यप्रकरमकरन्दं विकिरति तवास्मिन् मन्दारस्तबगसुभगे यातु चरणे निमज्जन् मज्जीव करणचरण षट्चरणदान पदन्यास क्रीडा परिचयमिवारब्धुमनस स्खलन्दस्ते घेलं भवनकलहंसा न जहति अतस्तेषां शिक्षां सुभगमणिमञ्जीररणितच्छलादाचक्षाणं चरणकमलं चारुचरिते गदास्ते मञ्जत्वं द्रुहिणहरिरुद्रेश्वरभृतः शिव स्वच्छच्छाया घटितकपटप्रच्छदपटः त्वदीयानां भासां प्रतिफलनरागारुणतया शरीरी शृङ्गारोरस इव दृशां दोग्धि कुतुकम् अराळा केशेषु प्रकृतिसरला मन्दहसिते गिरीशाभा चित्ते दृशदुपलशोभा कुचतटे भृशं तन्वी मध्ये पृथुरुरसिजारोहविषये जगत्त्रातुं शम्भोर्जयति करुणा काजिदरुणा कळङ्ग कस्तूरी रजनिकरबिम्बं जलमयं कलाभिकर्पूरैर्मरतककरण्डं निबिडितम् अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरं विधिर्भूयो भूयो निबिडयति नूनं तव कृते पुरारातेरन्दपुरमसि ततस्त्वच्चरणयोः सपर्यामर्यादा तरलकरणानामसुलभा तथा ह्येते नीताः शतमखमुखाः सिद्धिमतुलां तव द्वारोपान्दस्थितिभिरणिमाद्याभिरमराः कळत्रं वैधात्रं कति कति भजन्ते न कवय श्रियो देव्याः को वा न भवति पतिः कैरपि धनैः
महादेवं हित्वा तव सती नामचरमे कुचाभ्यामासङ्गः कुरवकतरोरप्यसुलभः गिरामाहुर्देवीं द्रुहिणगृहिणीमागमविदो हरेः पत्नीं पद्मां हरसहचरीमद्रितनयां तुरीया कापि त्वं दुरधिगमनिस्सीममहिमा महामाया विश्वं भ्रमयति परब्रह्ममहिषी कदा काले मातः कथय कलितालक्तकरसं पिबेयं विद्यार्थी तव चरणनिर्नेजनजलम् प्रकृत्या मूकानामपि च कविताकारणतया कदा धत्ते वाणी मुखकमल ताम्बूल रसता सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रतेः पातिव्रत्यं शिथिलयति रम्येण वपुषा चिरञ्जीवन्नेव क्षपितपशुपाशव्यतिकरः पुरानन्दाभिख्यं रसयति रसं त्वद्भजनवान् प्रदीपज्वालाभिर्दिवसकरनीराजनविधि सुधासूतेश्चन्द्रोपलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणं त्वदीयाभिर्वाग्भिस्तव जननी वाचां स्तुतिरियम् श्रीमहात्रिपुरसुन्दर्यै नमः श्रीललिताम्बिकायै नमः परदेवतायै नमः श्रीमहादेवगुरवे नमः ॐ तत्सत् सर्वं शिवं सम्पूर्णं शुभम्।